स्रग्भिः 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 सन्तानजाभिः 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 मधुर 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 मधुरस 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 स्यन्द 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 सन्दोहिनीभिः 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 पाटीरैः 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 प्रौढचन्द्र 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 आतपचय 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 सुषमा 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 लोपनैः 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 लेपनैः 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 च च च धूपैः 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 काल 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 अगरूणाम् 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 अपि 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 सुरसुदृशः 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 विस्रम् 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 अर्चासु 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 यस्याः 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 गन्धम् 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 रुन्धन्ति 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 सा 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 वह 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 चिरम् चिरं चिरम् असुरभिदः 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 नाभिः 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 अव्यात् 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 अभव्यात् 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 स्रग्भिः सन्तानजाभिः स्रग्भिः सन्तानजाभिः स्रग्भिः सन्तानजाभिः मधुर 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 स्रग्भिः सन्तानजाभिर्मधुर स्रग्भिः सन्तानजाभिर्मधुर स्रग्भिः सन्तानजाभिर्मधुर प्रमधुरसस्यन्द मधुरसस्यन्द मधुरसस्यन्द सन्दोहिनीभिः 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 पाटीरैः प्रौढचन्द्र फाटीरै प्रौढचन्द्र फाटीरै प्रौढचन्द्र आतपचय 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 पाटीरैः प्रौढचन्द्रातपचय पाटीरै प्रौढचन्द्रातपचय पाटीरै प्रौढचन्द्रातपचय सुषमालोपनैः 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 लेपनैश्च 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 सुषमालोपनैर्लेपनैश्च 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 धूपैः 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 कालागरूणामपि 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 धूपैः कालागरूणामपि धूपैकालागरूणामपि धूपैकालागरूणामपि सुरसुदृशो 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 विस्रमर्चासु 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 यस्याः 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 गन्धम्
गन्धं गन्धं रुन्धन्ति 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 सावश्चिरम् सावश्चिरं सावश्चिरम् असुरभिदो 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 नाभिरव्यादभव्यात् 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 स्रग्भिः सन्तानजाभिर्मधुरमधुरसस्यन्द सन्दोहिनीभिः स्रग्भिसन्तानजाभिर्मधुरमधुरसस्यन्द सन्दोहिनीभिः स्रग्भिसन्तानजाभिर्मधुरमधुरसस्यन्द सन्दोहिनीभिः पाटीरैः प्रौढचन्द्रातपचय सुषमालोपनैर्लेपनैश्च पाटीरै प्रौढचन्द्रातपचय सुषमालोपनैर्लेपनैश्च पाटीरै प्रौढचन्द्रातपचय सुषमालोपनैर्लेपनैश्च धूपैः कालागरूणामपि सुरसुदृशो विस्रमर्चासु यस्याः धूपैकालागरूणामपि सुरसुदृशो विस्रमर्चासु यस्याः धूपैकालागरूणामपि सुरसुदृशो विस्रमर्चासु यस्याः गन्धं रुन्धन्ति सावश्चिरम् असुरभिदो नाभिरव्यादभव्यात् गन्धं रुन्धन्ति सावश्चिरम् असुरभिदो नाभिरव्यादभव्यात् गन्धं रुन्धन्ति सावश्चिरम् असुरभिदो नाभिरव्यादभव्यात् स्रग्भिः सन्तानजाभिर्मधुरमधुरसस्यन्द सन्दोहिनीभिः पाटीरैः प्रौढचन्द्रातपचय सुषमालोपनैर्लेपनैश्च धूपैः कालागरूणामपि सुरसुदृशो विस्रमर्चासु यस्याः गन्धं रुन्धन्ति सावश्चिरम् असुरभिदो नाभिरव्यादभव्यात्।